मध्वा मुनयः सर्वे परां सिद्धिमनोगताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्वेऽपि नोपजायन्ते प्रलये न व्यगन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो याति भारत सर्वयोनिषु कौन्तेय भूतयः सम्भवन्ति याः तासां ब्रह्ममहद्योनिरहं बीजप्रदः पिता प्रकृतिसम्भवाः निबध्नन्ति महाभावो देहे नमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनां तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्सन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्य उत्तमं प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजःसत्त्वं तमश्चैव तमःसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाशोपजायते ज्ञानं यदा तदा विद्यात् विरुद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणां वशमस्नुवा रजस्येतानि जायन्ते विरुद्धे प्रतदर्शः अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विरुद्धे कुरु नन्दन यदा सत्त्वे प्रवृत्ते तु प्रलयः याति देववत् तदोत्तमं लोकान् अमरान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूलयोनिषु जायते कर्मणस्सूतस्याहुस्सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च वेत्ति मद्भावं सोऽपि गच्छति गुणानीतानि नित्यत्रीणि देहेन समुद्भवान् जन्ममृत्युजरा दुःखे मुक्तो मुक्तमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीणानेतादीतो भवति प्रभो किमाचारः कथैश्चैतां स्त्रीगुणानतिवर्तते श्रीभगवानुवाच प्रकाशै च प्रवृत्तिः च मोहमेव च पाण्डव न द्वेष्टि समृद्धानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचार्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समदोषाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोः तुल्यस्तुल्यो मित्रादिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मामचयो विचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठा अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन